ॐ श्रीसूर्यदेवाय नमः हंसो भानुः सहस्रांशु स्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्ताण्डो मिहिंशु मां आदि त्यश्नोष्णुघो सूर्योर्यमाव्रध्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करोकगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्गहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गवस्त्रीहस्तस्त्रिव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वार्को भानुमान्बयनाशनः छन्दोष्वो वेदवेद्यश्च बास्वान्पूषावृषा कपिः एकचक्ररतो मित्रो मन्दे हरिस्तमिस्रः दैत्यहो पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तार्श्यवाहनः दिक्पतिः पद्मनिनाथः कुशेशया करो हरिः कर्मरश्मि कस्य पात्मजः येभिः सप्ततिसङ्ख्याकहे पुण्यै सूर्यस्य नामाभिः इति स्कन्दपुराणे काशीखण्डे श्रीसूर्यसप्ततिनामस्तोत्रं सम्पूर्णम्